नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं सप्तविंशः सर्गः। त्रिशिरोवधः। करं तु रामाभिमुखं प्रयान्तं वाहिनीपतिः राक्षसत्रिशिरा नाम सन्निपत्येदमब्रवीत्। मां नियोजय विक्रान्त सन्निवर्तस्व साहसात् पश्य रामं महाबाहुं संयुगे विनिपातितं प्रतिजानामि ते सत्यम् आयुधं चाकमालभे यथा रामं वदिष्यामि वदार्हं सर्वरक्षसाम् अहं वास्य रणे मृत्युः एष वा समरे मम विनिवृत्य रणोत्साहान् मुहूर्तं प्राश्निको भव प्रहृष्टो वाहते रामे जनस्थानं प्रयास्यसि मयि वा निहते रामं संयुगायोपयास्यसि करस्त्रिशिरसा तेन मृत्युलोभात् प्रसादितः गच्छ युध्येद्यनुज्ञातः राघवाभिमुखो ययौ त्रिशिराचरतेनैव बाजियुक्तेन भास्वताम् अभ्यद्रवत्रने रामं त्रिशृङ्ग इव पर्वतः शरदारासमूहान् सह महामेघ इवोत्सृजन् व्यसृजः सदृशं नादं जलार्द्रस्य तु दुन्दुभेः आगच्छन्तं त्रिशिरसं राक्षसं प्रेक्ष्य राघवः धनुषा प्रतिजग्राह विदून्वन् सायकांक्षितान् ससम्प्रकारस्तु मूलः रामत्रिशिरसोर्महान् बभूवातीव बलिनोः सिंहकुञ्जरयोरिव ततस्त्रिशिरसा बाणैः ललाटे ताडितस्त्रिभिः अमर्षि कुपितो रामः संरब्धम् इदमब्रवीत् अहो विक्रमशूरस्य राक्षसस्येदृशं बलं पुष्पैरिव शरैर्यस्य ललाटेऽस्मि परीक्षतः ममापि प्रतिगृह्णीष्व शराञ्चाबगुणच्युतान् एवमुक्त्वा तु संरब्धः शरानाशी विशोपमान् त्रिशिरो वक्षसि क्रुद्धः निजगान चतुर्दश चतुर्भिस्तुरगानस्य शरैः सन्नतपर्वभिः न्यपातयत तेजस्वी चतुरस्तस्य वाजिनः अष्टभिः सायकैः सूतं रथोपस्थान्यपातयत् रामश्चिच्छेदबाणेन ध्वजं चास्य चमुच्छ्रितं ततो हतरतात् तस्माद् उत्पतन्तं निशाचरं बिभेद रामस्तं बाणैः हृदये सोऽभवज्जटः सायकैः शाप्रमेयात्मा सामर्शस्तस्य रक्षसः शिरांस्य पादयन् रामः वेगवद्भिस्त्रिभिषितैः सभूमौ रुधिरोद्गारि रामबाणाभिपीडितः न्यपतत्पतितैः पूर्वं स्वशिरोभिर्निशाचरः हतशेषास्ततो भग्नाः राक्षसाकरसंश्रयाः द्रवन्ति स्म न तिष्ठन्ति व्याघ्रत्रस्ता मृगा इव तान् करो द्रवतो दृष्ट्वा निवर्त्य ऋषितः स्वयं राममेवाभिदुद्राव राघुश्चन्द्रमसंयता। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे त्रिशिरोवधो नाम सप्तविंशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।